वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते प्रथमतः सर्वेषां स्वागतं व्याहरामि। अहं एस्.एल्.पी. आञ्जनेय शर्मा। अद्य नानुबन्धकृतम् अनेकाल्त्वं, नानुबन्धकृतम् अनेजन्तत्वं, नानुबन्धकृतमसारूप्यम् इति परिभाषात्रयं व्याख्यातुम् इच्छामि। तत्र कारणं प्रायशः एतत् परिभाषात्रय सम्बन्धि विषयाः पूर्व परिभाषाद्वये अनेकान्ताः अनुबन्धाः एकान्ताः अनुबन्धाः इति परिभाषा विवरणावसरे तत् आकरग्रन्थ प्रदर्शनावसरे च प्रायशः आगता एव विषयाः अपि च अल्पीयानेव विषयः अस्ति। अतः परिभाषात्रयमपि एकस्मिन्नेव पाठे अध्यापयितुं प्रयत्नः क्रियते। तत्र सर्वेषामपि विषयसूचनं कयाचिद्रीत्या क्रियते, तत्र अवधानं दीयतां। तत्र यतोहि एकैकस्याः परिभाषायाः मुख्यांशाः वक्तव्याश्चेत् बहु भवति इति कृत्वा एकस्याः परिभाषायाः कृते विषयाः दीयन्ते, तद्वदेव अन्यासु परिभाषास्वपि भवति इति ज्ञातुं शक्यते इति कृत्वा काचन रीतिः अत्र आश्रिता इति भवद्भिः ज्ञातव्यं। तत्र प्रधानांशाः अवतारिकाग्रन्थः, तस्य विवरणञ्च परिभाषार्थः, तस्याः इत्युक्ते परिभाषायाः ज्ञापनं। प्रथमपरिभाषास्थले सिद्ग्रहणस्य अनेकाल्सित् सर्वस्य इति सूत्रे सिद्ग्रहणस्य चारितार्थ्यम्, अन्यत्र फलं, तत्र एका शङ्का, समाधानम् इत्येवं रूपेण प्रथमपरिभाषास्थले चलति। एवमेव नानुबन्धकृतमनेजन्तत्वम् इत्यत्रापि अवतारिकाग्रन्थः, तस्य विवरणं, परिभाषार्थः, ज्ञापनम् इत्यादयः अंशाः तत्रापि भवन्ति। तत्काले ते विषयाः अवधेयाः। एवं नानुबन्धकृतमसारूप्यम् इत्यत्रापि पूर्ववदेव विषयाः, ज्ञापनादिविषयाः भवन्ति इति युष्माभिः ज्ञातव्यं। विशिष्य तु तत्तत् सन्दर्भे ज्ञातुं शक्यन्ते। तत्र प्रथमतः उपोद्घातरूपेण अस्माभिः कश्चन विशेषः उपस्थापनीयः इति कृत्वा इदानीम् अनेकान्ताः अनुबन्धाः एकान्ताः अनुबन्धाः इति परिभाषाद्वयम् अनुबन्धविषये पूर्वं व्याख्यातं। तत्र अनेकान्तत्वपक्षः अपि भाष्ये अस्ति, परन्तु तत्तु केवलम् एकदेशीमतं। सिद्धान्तपक्षस्तु एकान्ताः इत्येव सिद्धान्तपक्षः। अतएव तस्य लोपः इति सूत्रभाष्ये एकान्ता इत्येव न्याय्यम् इति प्रतिपादितम् इत्येतावान् अंशः पूर्वपाठे अस्माभिः ज्ञातः। इदानीं तत्र शङ्का भवति, यदि एकान्तत्वपक्षानुबन्धानाम् एकान्तत्वपक्षः सिद्धान्ततया स्वीक्रियते तदा एकैका शङ्का सम्भवति। तादृशशङ्कायाः समाधानम् एताभिः परिभाषाभिः वक्तव्यं भवति इति सामान्यतः स्थितिः। तत्र इदानीं तत्र अस्याः परिभाषायाः अवतारिका, अस्याः नाम प्रथमपरिभाषा किं, नानुबन्धकृतम् अनेकाल्त्वम् इति परिभाषा। तस्याः अवतारिकाग्रन्थः कथमस्ति इत्युक्ते, ननु एकान्तत्वे अनेकाल्त्वादेव औषादीनां सर्वादेशत्वसिद्ध्या अनेकाल्सित् सर्वस्य इति सूत्रे सिद्ग्रहणं व्यर्थम्, अत आह नानुबन्धकृतम् अनेकाल्त्वम् इति तत्र अवतारिकाग्रन्थः वर्तते। तत्र इदानीं वस्तुतः एकान्तत्वपक्षस्वीकारानन्तरं काचन शङ्का भवति। इदानीम् अष्टनिशब्दात् जस् प्रत्यये अष्टाभ्य औष् इत्यनेन जसः औष् आदेशे, शित्वात् सर्वादेशे जसः सर्वस्य स्थाने औ आदेशे
अष्टन् औ अनन्तरम् अष्टौ इति रूपं भवति इति स्थितिः। परन्तु इदानीं तत्र अनुबन्धः यदा अवयवाः इति निश्चयः कृतः तदा अनुबन्धानां बोधक अवयवत्वे स्वीकृते सिद्धान्तिते अष्टाभ्य औष् इत्यादि सूत्रविहितानाम् औषादीनाम् अनेकाल्त्वादेव अनेकाल्सित् सर्वस्य इति सर्वादेशत्वसिद्धौ षिद्ग्रहणं व्यर्थं खलु इति शंका वर्तते। तच्छंका समाधानपरतया स्वीकृता एषा परिभाषा नानुबन्धकृतम् अनेकाल्त्वम् इति। परिभाषायाः अर्थः तस्याः परिभाषायाः अर्थः एवम् अनुबन्धकृतम् अनेकाल्त्वम् अनेकाल्सित् सर्वस्य इति सर्वादेशता प्रयोजकं न भवति। अनुबंध विनिर्मुक्ते शब्दे यदि अनेकाल्त्वम् अस्ति तदेव सर्वादेशता प्रयोजकम् इति परिभाषार्थः। इदानीम् अनुबंध शब्दार्थः पूर्वमेव ज्ञातः। इदानीम् अनङ् आनङ् ऋतुद्वन्द्वे आनङ् आदेशः, आनङ् आदेशे ङकारः यत्संज्ञको भवति अतः अनुबन्धः अकारोपि गच्छति आन् अवतिष्ठते। इदानीम् अनुबन्ध विनिर्मुक्तः आन् इति सः अनेकाल् वर्तते अतः तत्र अनेकाल्सित् सर्वस्य इति सूत्रेण सर्वादेशत्वं भवति। अथवा एतादृशस्थले अन्यत्रापि इदानीं यत्र अनुबन्ध रहिते अनेकाल्त्वं भवति तत्र अनेकाल्सित् सर्वस्य इत्यनेन अनेकाल्त्वात् सर्वादेशत्वं भवति। अनुबन्धेन सह अनेकाल्त्वं भवति चेत् तादृशम् अनेकाल्त्वम् अनेकाल्सित् सर्वस्य इति परिभाषा प्रवृत्ति प्रयोजकं न भवति इति तस्याः अर्थः। इदानीम् एवं तत्र परिभाषार्थः वर्णितः खलु। इदानीम् अत्र षिद्ग्रहणस्य चारितार्थ्यम् एवं भवति। अष्टाभ्य औष् इत्यादि सूत्रविहितेषु औषादिषु अनुबन्ध विनिर्मुक्ते शब्दे अनेकाल्त्वाभावात्, यतोहि तत्र औ इत्येव अवशिष्यते, अनेकाल्त्वाभावात् सर्वादेशतायाम् अप्राप्तायां तदर्थम् अनेकाल्सित् सर्वस्य इति सूत्रे षिद्ग्रहणं चरितार्थम्। अन्यत्र फलं तु अर्वन्तौ अर्वन्तः इत्यत्र अर्वन् शब्दात् निष्पन्नयोः एतादृशयोः पदयोः अर्वणस्त्रसावनयः इति सूत्रेण विहितस्य तृ इत्यादेशस्य सर्वादेशत्वाभावः। अर्वन्तौ अर्वन्तः इत्यत्र अर्वणस्त्रसावनयः इत्यनेन तृ आदेशः विहितः। तस्य अर्थस्तु नयारहितस्य अर्वन्नन्तस्य अङ्गस्य तृ इत्यादेशः स्यात् न तु सौ इति। तत्र तृ इत्यादेशे ऋकारः इत्संज्ञको भवति। इदानीम् अनुबन्धसहिते अत्र अनेकाल्त्वं वर्तते अतः अनुबन्धसहितम् अनेकाल्त्वम् अनेकाल्सित् सर्वस्य इत्येतत् प्रवृत्ति प्रयोजकं न इत्युक्तत्वात् तृ आदेशः सर्वादेशः न भवति। अत्र सर्वादेशत्व अभाव एव अन्यत्र फलम्। अत्र काचित् शंका जायते। भूधातोः लुटि तिबादिषु कृतेषु भूति इति स्थितौ लोटः प्रथमस्य डारवृसः इति सूत्रेण तिपः सर्वस्य स्थाने डा आदेशे भविता इति रूपेण भाव्यम्। एवं भूधातोः लिटि तिबादिषु कृतेषु भूति इति स्थितौ परस्मैपदानां नलतुसु स्थलथुस नल्वमाः इति सूत्रेण तिपः सर्वस्य स्थाने नल् आदेशे बभूव इति भवति। तत्र परस्मैपदानाम् इति सूत्रस्य अर्थः लिटः तिबादीनां नवानां नलादयः नव क्रमात् स्युः आदेशाः स्युः इति तस्य सूत्रस्य अर्थः। तथा च इदानीं डा नल् इत्यनयोः अनेकाल्त्वम् अनुबन्धकृतमेव
इति सर्वादेशता इष्टा न स्यात्। अत्र सर्वादेशता तु इष्टा, परन्तु अत्र अनेकाल्त्वं शित्वं नास्ति, अनेकाल्त्वं तु अनुबन्धकृतमेव। अतः अत्र सर्वादेशता न स्यात्, इष्टसिद्धिश्च न स्यात् इति शङ्का। अस्याः शङ्कायाः समाधानम् एवं डा नल् इत्येतौ स्वतः प्रत्ययौ न, प्रत्ययाधिकारे पाठाभावात्। यदा तिपः स्थाने आदेशतया प्रवर्तेते तदैव स्थानिवद्भावेन तयोः प्रत्ययत्वं सिद्ध्यति। तदा एव प्रत्ययादित्वेन चुटु इत्यादेः प्रवृत्त्या डादीनाम् अनुबन्धत्वम् इत्संज्ञा सिद्ध्यति। प्रत्ययाद्यौ चुटु इतौ स्तः इति तस्य सूत्रस्य अर्थः। अतः आदेशतया प्रवृत्तिकाले अनयोः प्रत्ययत्वाभावात् डादीनाम् अनुबन्धत्वाभावेन आनुपूर्व्यात् अनेकाल्त्वम् अस्ति। आनुपूर्व्यात् अनेकाल्त्वेन सर्वादेशत्वं सिद्ध्यति। ततः पश्चात् यद्यपि डादीनाम् अनुबन्धत्वं भवति तथापि पश्चात्काले जातम् अनुबन्धत्वं पूर्वकाले जायमानं सर्वादेशत्वं न वारयितुं प्रभवति इति समाधानम्। इदानीम् अत्र मतद्वयं वर्तते। इत्संज्ञावत्वम् अनुबन्धत्वम् इति एकं मतं, तदाश्रित्य समाधानमुक्तम्। इत्संज्ञा योग्यत्वम् अनुबन्धत्वम् इति शेखरकारमतं वर्तते। नागेशस्यैव ग्रन्थान्तरे एवं वर्तते। इदानीं इत्संज्ञा योग्यत्वम् अनुबन्धत्वम् इति स्वीक्रियते चेत् तदा डादिविषये तत्र कथं व्यवस्था कर्तव्या इत्युक्ते तत्र प्रश्लेषः कर्तव्यः। लुटः प्रथमस्य डारौरसः इत्यत्र डा आ तयोः दीर्घ सवर्णदीर्घे डा डा इति प्रश्लिष्टनिर्देशः आकारः आकारस्य प्रश्लेषः कर्तव्यः। एवं नलतुसु स्थलतुसु नल्वमाः इत्यत्रापि नल् इति न एकः अच् न अल् इति उभयोः अतोगुणे सूत्रेण पररूपे नल् इति भवति। तस्य प्रश्लेषेण अकारस्य स्वीकारे अनेकाल्त्वं भवति। तथा च डा इत्यस्य नल् इत्यस्य च प्रश्लेषेण सर्वादेशत्वं संसाधनीयम्। तथा च शेखरमते प्रश्लेषद्वारा सर्वादेशत्वं सम्पादनीयं। पूर्वमते तु मतान्तरे तु इत्संज्ञकत्वम् इति मते तु तत्र प्रवृत्तिकाले इत्संज्ञा अभावात् स्वत एव आनुपूर्व्यात् अनेकाल्त्वात् सर्वादेशत्वं सिद्ध्यति इति तत्र अभिप्रायः। अत्र मते डादिविषये तु सर्वादेशत्वं विना अनुबन्धत्वस्यैव अभावेन आनुपूर्व्यात् सिद्धम् इति मूलवाक्यं वर्तते। परिभाषेन्दुशेखरे डादिविषये तु सर्वादेशत्वं विना अनुबन्धत्वस्यैव अभावेन आनुपूर्व्यात् सिद्धम् इति तत्र वाक्यं वर्तते। तद्वाक्यस्य अर्थः जागरूकतया द्रष्टव्यः। तत्र एव शब्दः अप्यर्थकः, स च भिन्नक्रमः अन्यत्र योजनीयः। एवं कृत्वा तस्य तत्र अपेक्षितार्थः कः इत्युक्ते तद्वाक्यस्य अनुबन्धत्वस्य अभावेन विनापि, अर्थात् इत्संज्ञायोग्यतया अनुबन्धत्वेन परिभाषा प्रवृत्त्यापि आ इत्यानुपूर्व्यात् सर्वादेशत्वं सिद्धम् इति तद्वाक्यस्य अर्थः कथञ्चित् क्लेशेन अर्थः सम्पादनीयः इति निवेदयामि। एतदेव उक्तं मूले ननु एकान्तत्वे अनेकाल्त्वादेव औषादीनां सर्वादेशत्वसिद्ध्या अनेकाल् सूत्रे सिद्ग्रहणं व्यर्थम् अत आह नानुबन्धकृतम् अनेकाल्त्वम् सिद्ग्रहणमेव एतज्ज्ञापकम् तेन अर्वणस्तृ इत्यादेः न सर्वादेशत्वम् डादिविषये तु सर्वादेशत्वं विना अनुबन्धत्वस्यैव अभावेन आनुपूर्व्यात् सिद्धम् इति। अतः वस्तुतः एषा परिभाषापि अस्माभिः ह्यस्तनपाठे अथवा पूर्वपाठे तस्य लोपः इति सूत्रभाष्ये
उट्टङ्किता एव वर्तते इति कृत्वा अस्याः भाष्यारूढत्वम् अस्ति इति ज्ञातव्यम्। इदानीं नानुबन्धकृतम् अनेजन्तत्वम् इति परिभाषा। तस्य अवतरणिका ग्रन्थः एवमस्ति। नन्वेवमपि अवदातं मुखम् इत्यत्र फलोपोत्तरम् आत्वे कृते अदाप् इति घुसंज्ञाप्रतिषेधो न स्यात्। दैपः पकारसत्वे अनेजन्तत्वात् आप्त्वा प्राप्त्या फलोपोत्तरं पकाराभावेन अस्य दाप्त्वा भावात् अत आह नानुबन्धकृतम् अनेजन्तत्वम् इति एवं अवतारिका ग्रन्थः दृश्यते। तत्र तस्य विवरणम् एवं अस्माभिः कर्तुं शक्यते। नन्वेवमपि इत्युक्ते एकान्तत्वपक्षे प्राप्तस्य दोषस्य एकस्य एवं पूर्वोक्तरीत्या वारणेपि अन्यः दोषः वर्तते इति तत्र शङ्का। अवदातं मुखम् इत्यत्र इदानीं व्याख्यायते। नानुबन्धकृतम् अनेजन्तत्वम् इति तस्य अवतारिका एवं वर्तते मूले। नन्वेवमपि अवदातं मुखम् इत्यत्र फलोपोत्तरम् आत्वे कृते अदाप् इति घुसंज्ञाप्रतिषेधः न स्यात्। दैपः पकारसत्वे अनेजन्तत्वात् आत्वा प्राप्त्या फलोपोत्तरं पकाराभावेन अस्य दाप्त्वा भावात् अत आह नानुबन्धकृतम् अनेजन्तत्वम् इति। अत्र तस्य विवरणम् एवं क्रियते। तत्र अनुबन्धाः एकान्ताः इति पक्षः खलु वर्तते। अनुबन्धाः एकान्ताः इति स्वीकारे अवदातं मुखम् इत्यादौ अवपूर्वकात् दैप् धातोः फलोपात् अनन्तरम् आदेच उपदेशेशिति इति आत्वे कृते अदाप्त्वात्। इदानीं पकारो नास्ति, अतः अदाप्त्वात् दाधाघवदाप् इति घुसंज्ञा प्रतिषेधः न स्यात्। अदाप् इति प्रतिषेधः न स्यात्। दैपः पकारसत्वे अनेजन्तत्वेन। इदानीं दैप् इति दशायां धातुः पकारान्तः एजन्तो न भवति। अनेजन्तत्वेन तत्र आत्वा प्राप्तिः आदेशोपदेशेषिति सूत्रेण आत्वा प्राप्तिः। दैप्त्वेपि तत्र दाप्त्वा अभावात् फलोपोत्तरञ्च एकाराभावेन दाप्त्वा भावात् फलोपोत्तरञ्च पकाराभावेन दाप्त्वा भावात् इति शंका वर्तते। तत् समाधानपरतया स्वीकृता एषा परिभाषा नानुबन्धकृतम् अनेजन्तत्वम् इति। तत्र परिभाषार्थः एवम्। अनुबन्धकृतम् अनेजन्तत्वम् आदेच उपदेशेशितीति शास्त्रप्रवृत्ति प्रतिबन्धकं न भवति। अनुबन्धकृतम् अनेजन्तत्वं प्रवृत्ति प्रतिबन्धकं न भवति। अनुबन्ध विनिर्मुक्ते शब्दे यदि अनेजन्तत्वम् अस्ति तदेव आदेच उपदेशेशिति इत्यादि शास्त्र प्रवृत्ति प्रतिबन्धकं भवति इति परिभाषार्थः। इदानीम् अनुबन्ध हेतुकः एजन्तत्वाभावः अत्र शास्त्रे न स्वीक्रियते। तेन दैपः पकारः अत्र एजन्तत्वे, अत्र इत्युक्ते दैप् धातोः एजन्तत्वे बाधकः न भवति। तत्सत्वेपि दैपः एजन्तत्वात् आदेच उपदेशेशिति इति सूत्रेण ऐकारस्य आप्त्वे दाप्त्वं सूपपन्नम्। अतः अदाप् इति घुसंज्ञा निषेधः भवत्येव इति तात्पर्यम्। तथा च घुसंज्ञा प्रतिषेधे किं फलम् इत्युक्ते इत्थं घुत्वा अभावात् दोदद्घोः इति दाधातोः दथ आदेशापत्ति दोषः न, अथवा अच उपसर्गात्तः इति सूत्रेण तत्र तकारादेशापत्तिरूपदोषोऽपि वा न इति ज्ञातव्यम्। अत्र ज्ञापकं किम्
इत्युक्ते उदीचां माङो व्यतिहारे इत्यत्र माङ इति मेङः कृतात्वनिर्देशः एव अत्र ज्ञापकः। उदीचां माङो व्यतिहारे इति सूत्रे माङः इति मेङ् धातोः मेङ् प्रणिधाने इति धातोः मे इत्यत्र एकारस्य आकारे कृते माङः इति निर्देशः। आदेच उपदेश इति उपदिश्यमानस्य एजन्तस्य आत्मविधानात् इह मेङि ङकारसत्वे एजन्तत्वाभावात् आत्मा अप्राप्तेः कृतात्वनिर्देशः असङ्गतः। एवं निर्देशः असङ्गतः सन् ज्ञापयति नानुबन्धकृतम् अनेजन्तत्वम् इति परिभाषां ज्ञापयति। ज्ञापिते तु तत्र चारितार्थ्यं कथं परिभाषा स्वीकारे तु ङकारस्य अनुबन्धत्वात् तत्कृतस्य अनेजन्तत्वस्य अस्वीकारात् एजन्तत्वेन कृतात्वनिर्देशः संगत एव। अतः निर्देशस्य चारितार्थ्यं साङ्गत्यं वर्तते। न च उपदेश एव अनुबन्धलोपः ततः धातुसंज्ञा इति सिद्धान्तानुसारेण मेङ् इत्यवस्थायां धातुत्वाभावात् कथम् आत्वम् इति वाच्यम्। इत्युक्ते आदेच उपदेशेसिति इति सूत्रे धातोः इत्यनुवर्तते इति एजन्तस्य धातोरेव आत्वम् इत्यभिप्रायेण शङ्का। तत्र समाधानं तत्र आदेशोपदेशेसिति इति सूत्रे धातोः इत्यस्य निवृत्त्यङ्गीकारात् एतादृशांशाः अन्यतः ज्ञातव्याः। नेक्स्ट इयं परिभाषा दाधाघवदाप् इत्यत्र भाष्ये स्पष्टा। इयं परिभाषा दाधाघवदाप् इत्यत्र भाष्ये स्पष्टम् उल्लिखिता वर्तते। तथा हि दाधाघवदाप् इत्यत्र भाष्ये प्रोक्तं दाप् प्रतिषेधे न दैपि अनेजन्तत्वात्। दाप् प्रतिषेधे तत्र अदाप् इति यदा दापः प्रतिषेधः कृतः तदा दाप् धातोरेव प्रतिषेधः भवति, दैप् धातोः प्रतिषेधः न प्राप्नोति। तथा सति अवदातं मुखम् इत्यत्र घुसंज्ञा प्रतिषेधो न स्यात् तर्हि दोदद्घोः इति दाधातोः दत्थादेशो वा अथवा दाधातोः आकारस्य अचोपसर्गात्तः तादेशो वा स्यात् इति। ननु च आत्वे कृते भविष्यति शंका, तद्धि आत्वं न प्राप्नोति इति समाधानं। किं कारणम्? अनेजन्तत्वात् इत्यादि उक्त्वा अन्ते प्रश्नपरम्परायां समाप्तायाम् अन्ते भाष्यकारेण उक्तम् अथवा आचार्यप्रवृत्तिर्ज्ञापयति नानुबन्धकृतम् अनेजन्तत्वम् इति। यदयम् उदीचां माङो व्यतिहारे इति मेङः सानुबन्धकस्य आत्मभूतस्य ग्रहणं करोति। आत्मभूतस्य नाम आत्वं प्राप्तस्य कृतात्वस्य ग्रहणं करोति तज्ज्ञापयत्याचार्यः नानुबन्धकृतम् अनेजन्तत्वम् इति। एवं तस्य लोपः इति सूत्रभाष्येपि पूर्वपाठे अस्माभिः दृष्टं नानुबन्धकृतम् अनेजन्तत्वम् इति परिभाषा तत्रापि उट्टङ्किता वर्तते। अतः एषा परिभाषा भाष्यारूढा। एतदेव उक्तं मूले उदीचां माङः इति निर्देशः अस्याः ज्ञापकः आदेच उपदेशेसिति इति सूत्रेण उपदिश्यमानस्य एजन्तस्य आत्वं क्रियते ङकारसत्वे एजन्तत्वाभावात् आत्मा प्राप्तेः तस्य असङ्गतिः। न च अस्याम् अवस्थायां तस्य धातुत्वाभावात्। अस्याम् अवस्थायां नाम मेङ् इति अनुबन्ध सहितत्वावस्थायां तस्य धातुत्वाभावात् कथम् आत्वं? तत्र धातोः इत्यस्य निवृत्तेः इति अन्यत्र विस्तरः स्पष्टं चेदं दाधाघवदाप् इति सूत्रे भाष्ये एवं तस्य लोपः इति सूत्रभाष्येपि उट्टङ्किता एषा परिभाषा। इदानीम् एतावता इयं परिभाषा यथा परिभाषेन्दुशेखरम् अस्माभिः सम्यक् ज्ञाता इति मत्वा
अनंतर परिभाषां प्रति गच्छामि। अनंतर परिभाषा नानुबन्धकृतम् असारूप्यम् इति अनंतर परिभाषा। तत्रापि प्रथमतः इदानीम् एकान्तत्वपक्षः यदा सिद्धान्तः कृतः तत्रापि शंका एवं शंका समाधान रूपेण परिभाषायाः आश्रयणं भवति। तत्र का शंका इत्युक्ते ननु अनुबन्धानाम् अवयवत्व स्वीकारे अनुबन्ध घटितस्यैव बोधकत्वेन का अण् प्रत्ययोः काणोः असरूपत्वात् वासरूपो स्त्रियाम् इति विकल्पेन बाधात् गोदः इत्यत्र कविषये अणपि आपद्येत। अनवयवत्वे तु न दोषः तदा कस्य अणश्च उभयोः समानरूपत्वेन केन अणः नित्यबाधात् तथा च एकान्तत्वपक्षो दुष्टः इति शंका। इत्युक्ते तत्र वासरूपो स्त्रियाम् इति एका परिभाषा। अस्मिन् स्त्रियधिकारे तत्र स्त्रियां तिन्नित्यधिकारः वर्तते। अस्मिन् स्त्रियधिकारे असरूपः अपवादप्रत्ययः उत्सर्गस्य वा बाधको भवति इति तस्य सूत्रस्य अर्थः। इदानीं कर्मण्यन् कर्मवाचके सुबन्ते उपपदे धातोः अण् स्यात् कुम्भकारः इत्यादौ अण् प्रत्ययो भवति। अनन्तरं तस्य अपवादतया आतोनुपसर्गेकः इति सूत्रेण कप्रत्ययः विहितः। गां ददातीति गोदः इत्यादौ अण् प्रत्ययं बाधित्वा कप्रत्ययः भवति गोदः इति भवति। तत्र कदापि अण् प्रत्ययः न भवति। अण् प्रत्ययः भवति चेत् गोदायः इति स्यात्, तन्न भवति इति स्थितिः। परन्तु इदानीं यदा अवयवाः अनुबन्धाः अवयवाः इत्युक्तं तदा कप्रत्यये ककारः अवयवः, अण् प्रत्यये नकारः प्यवयवः। इदानीं बोधकयोः क अण् प्रत्यययोः असरूपत्वम् अस्ति। अतः असरूपत्वात् किं भवति वासरूपो स्त्रियाम् इत्यनेन विकल्पतया बाधकत्वं स्यात्। नित्यबाधकत्वम् इष्टं, विकल्पतया बाधकत्वं स्यात्। विकल्पतया बाधकत्वे पक्षे गोदायः इति अनिष्टरूपमपि भवेत्। परन्तु अनवयवत्वपक्षः स्वीक्रियेत तदा तु क अणोः ककारः नकारश्च अवयवो न भवति। इदानीम् अवशिष्टः अकारस्तु स्वरूपः इति कृत्वा तत्र सा परिभाषा न प्रवर्तते। अतः अनवयवत्वपक्षे एव अस्माकम् इष्टं सिद्ध्यति, अवयवत्वपक्षे तु अयं दोषः भवति खलु इति शंका वर्तते। तादृश शंका समाधानपरतया एषा परिभाषा स्वीकृता नानुबन्धकृतम् असारूप्यम् इति। अत्र एवं अवधातव्यं, पूर्वं मया वासरूपो स्त्रियाम् इति सूत्रस्य अर्थः किञ्चित् दुष्टतया उक्तः इति मन्ये। अपवादप्रत्ययः उत्सर्गस्य वा बाधको भवति न तु स्त्रियां स्त्रियधिकारोक्तं विना इति तस्य सूत्रस्य अर्थः। तत् मनसा गृहीतव्यः। तथा च एतच्छंका समाधानपरतया स्वीकृता एषा परिभाषा नानुबन्धकृतम् असारूप्यम् इति। तत्र नानुबन्धकृतम् असारूप्यम् इति परिभाषायाः अर्थः एवं वर्तते। अत्र अवतारिकाग्रन्थस्य अर्थः अस्माभिः एवं ग्रहीतुं शक्यते। प्रथमतः केचन विषयाः ज्ञातव्याः। अत्र वासरूपो स्त्रियाम् इति एका परिभाषा वर्तते। असरूपः अपवादप्रत्ययः उत्सर्गस्य वा बाधको भवति स्त्रियधिकारोक्तं विना। स्त्रियामुक्तिम् इत्यधिकारोक्त प्रत्ययस्थलं परित्यज्य अन्यत्र असरूपः अपवादप्रत्ययः उत्सर्गस्य वा बाधको भवति इति तस्याः अर्थः। इदानीम् एवं परिभाषार्थः यदा स्वीक्रियते, इदानीं यदि अनुबन्धाः एकान्ताः इति पक्षः अस्माभिः सिद्धान्ततया स्वीकृतः, तदा कर्मण्यन् इति सूत्रविहितः अण् प्रत्ययः
तस्य अपवादतया विहितः आतोनुपसर्गे कः इति सूत्रेण विहितः कप्रत्ययश्च असरूपौ भवतः। तत्र प्रथमतः एवं ज्ञायताम्, कर्मण्यन् इति सूत्रं कर्मवाचके सुबन्ते उपपदे धातोः अण् स्यात् इति बोधयति। तस्य कुम्भकारः इत्यादीनि उदाहरणानि। आतोनुपसर्गे कः इति तस्य अपवादसूत्रं गां ददाति इति गोदः इत्यत्र तेन सूत्रेण कप्रत्ययो भवति। अयं कप्रत्ययः नित्यं बाधते अण् प्रत्ययम्, अतः तत्र गोदः इति एकमेव रूपं भवति इति स्थितिः। इदानीं शङ्का, यदि अनुबन्धौ क न इत्येतौ अनुबन्धौ क अण् प्रत्यययोः अवयवौ भवतः, तदा क अण् प्रत्यययोः असारूप्यमस्ति, समानरूपत्वं नास्ति। अतः वासरूपो स्त्रियाम् इत्यनेन विकल्पतया बाधकत्वे कप्रत्ययघटितम् एकं रूपं गोदः इति, तदभावपक्षे अण् प्रत्ययघटितं गोदायः इत्यपरं रूपमपि स्यात्, तच्च नेष्टम्। एकान्तत्वपक्षे अयं दोषः। अनेकान्तत्वपक्षे स्वीकृते तु क डकारयोः अवयवत्वाभावात् अवशिष्टः अकारः सरूप एव वर्तते इति कृत्वा तत्र वासरूपो स्त्रियाम् इति न प्रवर्तते। अतः विशेष विहितः कप्रत्ययः सामान्यविहितम् अणं नित्यतया बाधते इति इष्टसिद्धिर्भवति। परन्तु एकान्तत्वपक्षः खलु युष्माभिः सिद्धान्तत्वेन स्वीकृतः, तस्मिन् पक्षे अयं दोषः भवति खलु इति शङ्का। तत्समाधानपरतया स्वीकृता एषा परिभाषा नानुबन्धकृतम् असारूप्यम् इति। परिभाषायाः अर्थः अनुबन्धकृतम् असारूप्यम्। असारूप्यं नाम असरूपता, विरूपत्वं। वासरूपो स्त्रियाम् इति शास्त्रप्रवृत्तिप्रयोजकं न भवति। अनुबन्ध विनिर्मुक्ते शब्दे यदि असारूप्यम् अस्ति तदेव वासरूपो स्त्रियाम् इति शास्त्रप्रवृत्ति प्रयोजकं भवति इति परिभाषायाः अर्थः। प्रकृते क अण् प्रत्यययोः अनुबन्धकृतमेव असारूप्यं न तु अनुबन्धेतरकृतम्। अतः अत्र वासरूपो स्त्रियाम् इति परिभाषा न प्रवर्तते, तेन नित्यबाधकत्वमेव भवति इति प्रघट्टकस्य अर्थः। अत्र परिभाषायां ज्ञापकं किम् इति चेत् ददाति दधात्योर्विभाषा इत्यत्र न बाधकस्य शस्य विकल्पेन विधानम्। तत्र दा धातुः धा धातुः आकारान्तः, तस्य स्याद् व्यधाश्रु संस्रतीर्णवसा बहुरुलिह श्लेषश्वसश्च इति सूत्रेण न प्रत्ययः विहितः। तस्य बाधकतया ददाति दधात्योर्विभाषा इति सूत्रेण विकल्पतया शप्रत्ययः विहितः। ते अत्र शप्रत्यये कृते ददः दधः इत्यादि रूपाणि भवन्ति। इदानीं न प्रत्यये दायः धायः इत्यादि स्यात्। तत्र इदानीं ददाति दधात्योर्विभाषा इति सूत्रे विभाषाग्रहणम् एतत् परिभाषायाः ज्ञापकम्। कथम् इत्युक्ते अत्र उत्सर्गप्रत्ययः न प्रत्ययः, अपवादप्रत्ययः शप्रत्ययः। इदानीं तयोः अनुबन्धविशिष्टयोस्तयोः असरूपत्वात् स्वत एव विकल्पेन बाधे सिद्धे विकल्पविधानं व्यर्थं। विभाषा इति पदं निक्षिप्य तत्र विकल्पविधानं व्यर्थम्। एवं व्यर्थं सत् ज्ञापयति नानुबन्धकृतम् असारूप्यम् इति। तथा च न शप्रत्यययोः अनुबन्धकृतमेव असारूप्यम् इति। तत्र वासरूपो स्त्रियाम् इत्यस्य अप्रवृत्तौ ददाति दधात्योर्विभाषा इत्यत्र विभाषाग्रहणं चरितार्थम्। अन्यत्र फलन्तु गोदः इत्यादौ आतोनुपसर्गे कः इति
विहितेन कप्रत्ययेन कर्मण्यन् इति सूत्रविहितस्य अणः नित्यं बाध सिद्धिः अन्यत्र फलम्। नेक्स्ट एतदेवोक्तं मूले ददाति दधात्योर्विभाषा इति न बाधकस्य विकल्पविधानम् अस्यां ज्ञापकम्। तेन गोदः इत्यादौ नाण् न अण् इति वासरूपसूत्र नाण् इति वासरूपो स्त्रियाम् इति सूत्रे भाष्ये स्पष्टम् इति। तथा च अनेन किं लभ्यते परिभाषायाः ज्ञापनम् अन्यत्र फलं स्वांसे चारितार्थ्यम् इत्यादिकं सर्वं तत्र उक्तं। तत्र मूलकारेण वासरूपो स्त्रियाम् इति सूत्रे भाष्ये स्पष्टम् इत्यनेन अत्र वासरूपो स्त्रियाम् इति सूत्रे भाष्ये इयं परिभाषा उट्टङ्किता इति सूचितं। तत्र वासरूपो स्त्रियाम् इति सूत्रे भाष्ये परिभाषेयम् उपलभ्यते। तथा हि तत्र अनेकान्तत्वपक्षे दोषो न भवति। का अण् श ण इत्यादि स्थले वासरूपो स्त्रियाम् इति परिभाषा प्रवृत्तिरूपदोषः न भवति इति प्रतिपाद्य अनन्तरम् अथ एकान्ते दोष एव इति शङ्का कृता। एकान्ते च न दोषः इति समाधानम् उच्यते भाष्यकारेण। तत्र आचार्यप्रवृत्तिर्ज्ञापयति नानुबन्धकृतम् असारूप्यं भवति इति। यदयं ददाति दधात्योर्विभाषा शं शास्ति, शं नाम शप्रत्ययं शास्ति इति। अतश्च पूर्वोक्त अर्थ एव अत्र वासरूपो स्त्रियाम् इति सूत्रभाष्ये स्पष्टतया उल्लिखितः वर्तते इति एषा परिभाषा भाष्यवार्तिकयोः उपनिबद्धा इति अस्माभिः मन्तव्यम्। एवमेव तस्य लोपः इति सूत्रभाष्येपि प्राक्तनपाठो नाम एकान्तानुबन्धः इति पाठे अनेकान्तानुबन्धः इति पाठे च अस्माभिः किञ्चिदिव इयं परिभाषा एतद्भाष्यं स्पृष्टम्। अतः एतद्भाष्यं स्वतः अस्माभिः ज्ञातुं शक्यते इति कृत्वा अत्र उपसंहरामि। अत्र एताः परिभाषाः एकान्तत्वपक्षे अत्यन्तम् अपेक्षिताः, अनेकान्तत्वपक्षे तु एताः परिभाषाः नापेक्षिताः। परन्तु एकान्तत्वपक्षः युक्तिभूयिष्ठः वर्तते इति स एव न्याय्यः इति सिद्धान्तितत्वात् एतासां परिभाषाणां स्वीकारः अवश्यं कर्तव्यः। परन्तु केचिद् वदन्ति तत्र अनेकासित् सर्वस्य इति सूत्रे षड्ग्रहणात् अनुबन्धानाम् अल्त्वेन व्यवहारो नास्ति इति एकमेव ज्ञाप्यते। तद्वारा सिद्धाः एव एतास्तिस्रः परिभाषाः। तिसॄणां परिभाषाणां पृथक् पृथक् अपूर्वत्वं नापेक्षितम्, अनुबन्धानाम् अल्त्वं नास्ति। तेन एताः परिभाषाः सिद्धाः इति अपि केचन वदन्ति। अत्र कश्चन विषयः अनेकान्ताः अनुबन्धाः एकान्ताः अनुबन्धाः नानुबन्धकृतम् अनेकाल्त्वं नानुबन्धकृतम् अनेजन्तत्वं नानुबन्धकृतम् असारूप्यम् एतत् पञ्चानां परिभाषाणाम् अनुबन्धपञ्चकम् इति व्यवहारः क्वचित् देशे क्वचित् प्रान्ते वर्तते। अतः एतत् अनुबन्धपञ्चकम् अस्माभिः एतेषु पाठेषु सम्यक् ज्ञातं। तद्वारा अनुबन्धविषये अस्माकं ज्ञानं समीचीनं भवति इति चिन्तयन् एतावता अत्र उपसंहरामि। धन्यवादाः। पुनः पाठान्तरे मिलामः।